महादेवीतिशाब्रवीत अहम् ब्रह्म स्वरूपिणी मत्तः प्रकृति पुरुषात्मकं जगत्शून्यं चाशून्यं च अहम् आनन्दानन्दोऽहं विज्ञानाविज्ञाने अहम् ब्रह्मा ब्रह्मणि वेदितव्य अहम् पञ्चभूतान्य पञ्चभूतानि अहमखिलं जगत् वेदोऽहम् अवेदोऽहम् विद्याहम् अविद्याहम् अजाहम् अनजाहम् अदस्वर्दं चतिर्यक्चाहम् अहम् रुद्रेभिर्वसुभिश्चरामि अहम् आदित्यैरुतविश्वदेवैः अहम् मित्रावरुणावो विवर्मि अहमिन्द्राग्निहमस्विनावो अहम् सोमम् तुष्टारम्भूषणम् भगम् दधामि अहम् विष्णुमुरुक्रमब्रह्माणम् प्रजापतिम् दधामि अहम् दधामि द्रविणम् हविष्मते सुप्रावी यजमानाय सुन्वते अहम् राष्ट्रीसङ्गमनि वसूनाम् चिकितूषि प्रथमायज्ञानाम् अहम् स्वे पितरमस्य मर्दन्ममिव निरप्स्वन्तसमुद्रय एवम् वेद स देवीम् सम्पदमाप्नोतीति देवाब्रुवन् नमो देव्ये महादेव्ये शिवाय सत्तम् नमः नमः प्रकृत्यै भद्राय निहता प्रणता स्मृतां तामग्निवरुणां तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुजुष्टां दुर्गां देवीं शरणं प्रपद्ये महेश्वरान्नासित्रेते नमः देवीं वाचमजनन्तदेवास्तां विश्वरूपा पशवो वदन्ति शानो मन्द्रे स्मृजं दुहाना धेनुर्वाक्स्मानुपसुष्टुते तु ॐ कालरात्रिं ब्रह्मसुतां वैष्णवीं स्कन्दमातरम् सरस्वतीमदितिं दक्षदुहितरं नमामि पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदित्रिजनिष्दक्ष्याब्धुहिता तव तां देवा अन्वजायन्त भद्रा अमृतबन्धव कामो योनि कमला वज्रपाणिर्गुहासा मातृस्वार्भिन्द्र पुनर्गुहा सकला माया च पुरुच्चे सा विस्मातादि विद्यो महेशात्मशक्ति एषा विस्मोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्री महाविद्या य एवं वेद स शोकम् तदे ओम् नमस्तेऽस्तु भगवति मातरस्मान् पहि सर्वतः शेषाष्टौ वसवः शेषेकादश रुद्राः शेषा द्वादशादित्याः शेषा विश्वदेवा सोमपा असोमपाश्च शेषा यातु धाना असुरा रक्षांसि पिशाचा यक्षा सिद्धः शेषा सत्वरजस्तमांसि शेषा ब्रह्म विष्णु रुद्ररूपिणी शेषा प्रजापतिन्द्रमनवः शेषा ग्रहनक्षत्र ज्योतिंसि कला काष्ठादि कालरूपिणी तामहं प्रणौमि नित्यम् ॐ पापापहारिणीं देवीं भुक्ति मुक्ति प्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वेदिकार संयुक्तम् वितिहोत्र समन्वितं मर्देन्दुलसितं देव्या बीजं सर्वार्थ साधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ते परमानन्दमया ज्ञानाम्बुराशय वाङ्माया ब्रह्मस्वात्सष्ठं वक्त्र समन्वितं सूर्यो वाम श्रुत्रबिन्दु संयुक्तश्चातृतीयकः नारा